इति अध्वविषये च क्रोशं कुटिला नदी एकक्रोश परिमित दूरं नदी कुटिला वर्तते इति नाम अविच्छिन्न रूपेण एकक्रोश परिमिता कुटिलता यदि दृश्येत तर्हि क्रोश शब्दात् द्वितीया विभक्तिः भवति क्रोशं कुटिला नदी इति। अतः कालस्य उदाहरणं मासम् अधीते अध्वशब्दस्य उदाहरणं क्रोशं कुटिला नदी इति। इदानीम् अत्यन्तसंयोगे एव एतद् भवति। मासे एकवारम् अधीते, मासे द्विवारमेव अधीते, दिनद्वयमेव अधीते इत्युक्ते तदानीं तु नास्त्येव। इदानीं क्रोशस्य एकदेशमेव कुटिलता वर्तते नद्याः, तर्हि तदानीं नास्ति। क्रोशपरिमितदूरम् अविच्छिन्नरूपेण कुटिलता इति नद्याः भवति, तर्हि एव तत्र क्रोशम् इति द्वितीया विभक्तिः, अन्यथा द्वितीया नास्ति। एवं कर्मकारकं भवति, कर्मकारके सति द्वितीया विभक्तिः भवति, तच्च कर्म त्रिप्रकारकं भवति, निर्वर्त्यं, विकार्यं, प्राप्यम् इति। इदञ्च ईप्सिततमम् एव कर्म भवति, ईप्सिततमं कर्म एव कर्म भवति, न तु ईप्सितं कर्म। तच्च कर्म चतुर्धा वर्तते। औदासीन्येन यत् प्राप्यं, यच्च कर्तुः अनीप्सितं, संज्ञान्तरैः अनाख्यातं, यच्चापि अन्यपूर्वकम् इति। यच्चापि अन्यपूर्वकम् इत्येव उपपदविभक्तीनां विषये। एवञ्च वाक्यपदीयकारः सङ्गृह्णाति अमुमेव विषयं। निर्वर्त्यञ्च विकार्यञ्च प्राप्यञ्चेति त्रिधा मदं, तच्चेप्सिततमं कर्म चतुर्धान्यत्तु कल्पितम्, औदासीन्येन यत्प्राप्यं यच्च कर्तुरनीप्सितं, संज्ञान्तरैरनाख्यातं यच्चाप्यन्यपूर्वकम् इति वाक्यपदीयकारस्य कर्मकारकविषये श्लोकसङ्ग्रहः एवं वर्तते। एवञ्च निर्वर्त्यं, प्राप्यं, विकार्यम् इति त्रेधा ईप्सिततमं कर्म इति कर्मकारकम् एतावता विचारितम्। सम्प्रति करणकारकं नाम किम् इति विचारयिष्यामः। करणकारके सति तृतीया विभक्तिः विधीयते। करणं नाम साधनं, करणं नाम साधनम्। अर्थात् क्रियायाः परिनिष्पत्तौ यद् व्यापारात् अनन्तरं विवक्ष्यते तत् करणं भवति। क्रियायाः परिनिष्पत्तौ व्यापारात् अनन्तरं यद् इष्यते, यद् विवक्ष्यते तत् करणं भवति। तदेव उक्तं भर्तृहरिणा, क्रियायाः परिनिष्पत्तिः यद्व्यापारादनन्तरं विवक्ष्यते यदा तत्र करणं तत्तदा स्मृतम् इति। इदञ्च करणं किं भूतं, कीदृशं, कस्य करणम् इति नाम इत्युक्ते भगवान् पाणिनिः आह साधकतमं करणम् इति। क्रियासिद्धौ प्रकृष्टोपकारकं कारकं करणसंज्ञं स्यात् इति। क्रियासिद्धौ विशेषेण यत् उपकारकं कारकं वर्तते, साधनं वर्तते, तच्च साधनं करणसंज्ञां भजते इति सूत्रस्य तात्पर्यम्। तर्हि साधकतमं करणम् इति यत् सामान्यकरणमेव न, साधकतमं यत् वर्तते, परिनिष्पत्तौ व्यापारादनन्तरं यत् साधकतमं वर्तते,
प्रकृष्टम् उपकारकं वर्तते, अतएव वृत्तिकारेण प्रकृष्टोपकारकम् इति पदं निवेशितं। यत् प्रकृष्टं कारकं वर्तते, साधनं वर्तते, तत् प्रकृष्टं साधनं कारणम् इत्युच्यते। यत्र करणसंज्ञा भवति तत्र तृतीया विभक्तिः इति कर्तृकरणयोः तृतीया इति सूत्रेण करणकारके सति तृतीया विभक्तिः विधीयते। कर्तृकरणयोः तृतीया इति सूत्रस्य कोऽर्थः? अनभिहिते कर्तरि करणे च तृतीया विभक्तिः स्यात् इत्यर्थः। अनभिहिते कर्तरि करणे च तृतीया स्यात्। कर्ता यदि क्रियया न अभिधीयते तस्मिन् कर्तरि तृतीया विभक्तिः भवति। किं कर्ता क्रियया कदाचित् नाभिधीयेत वा इति पृष्टे एवं कदाचित् कर्ता क्रियया अभिधीयते, कदाचित् न अभिधीयते। यदा कर्ता क्रियया न अभिधीयते तदानीं तस्मिन् कर्तरि तृतीया विभक्तिः भवति। यदा रामेण बाणेन हतो वाली इति, अत्र रामः कर्ता, हननक्रियायाः कर्ता रामः, परन्तु सः क्रियया न अभिधीयते। अभिधानं तावत् तिङा भवितुमर्हति, कृदन्तेन भवितुमर्हति, कृता समासादिभिः अभिधानं भवितुमर्हति। अत्र कृत् वर्तते हतः इति, तेन कर्ता न अभिधीयते, रामः नाभिधीयते। तस्मात् अनभिहिते कर्तरि तृतीया भवति रामेण इति। हननक्रियायाः प्रकृष्टम् उपकारकं किम् इत्युक्ते बाणः। प्रकृष्टोपकारकं कुठारेण छिनत्ति। कृषीवलः वृक्षं कुठारेण छिनत्ति इति वाक्यम्। अस्मिन् वाक्ये कृषीवलः छिनत्ति, क्रियया कर्ता अभिधीयते। कृषीवलः इति कर्ता, छिनत्ति इति क्रियया अभिधीयते। अभिहितत्वात् तृतीया नास्ति, अनभिहिते एव तृतीया। अत्र कर्ता क्रियया अभिधीयते इति कारणतः प्रथमा कृषीवलः छिनत्ति। किं छिनत्ति? कं वा छिनत्ति? वृक्षं छिनत्ति। तस्मात् ईप्सिततमं कारकं कर्मसंज्ञं स्यात् इति वृक्षशब्दात् द्वितीया। केन छिनत्ति? चेतनक्रियायाः प्रकृष्टम् उपकारकं किं वर्तते? चेतनक्रियायाः प्रकृष्टं साधनं किमस्ति कर्तुः इत्युक्ते कर्तुः प्रकृष्टं साधनं कुठारः। कुठारेण छिनत्ति। छेदनक्रिया कुठारेण विना न संभवति इति कारणतः कर्तुः एषः कुठारः प्रकृष्टं साधनं वर्तते। अतएव क्रियासिद्धौ, चेतनक्रियासिद्धौ प्रकृष्टोपकारकम् अत्यन्तम् अनिवार्यम् उपकारकं साधनं करणसंज्ञं स्यात्। तस्मात् कुठारस्य करणसंज्ञा करणसंज्ञायां सत्यां कर्तृकरणयोः तृतीया इति सूत्रेण तृतीया विभक्तिः। तेन कृषीवलः कुठारेण वृक्षं छिनत्ति इति उदाहरणे कुठारेण इति तृतीया विभक्तिः सिद्धा करणसंज्ञायां सत्यां। तत्र वार्तिकं
प्रकृत्यादिभ्यः उपसंख्यानम् इति। क्वचित् प्रकृष्टोपकारकं नास्ति चेदपि तृतीया दृश्यते लोके। यथा प्रायेण याज्ञिकः प्रकृत्या साधुः इति। प्रकृत्या साधुः इत्यत्र साधुतायां प्रकृतिः प्रकृष्टं साधनं नास्ति, स्वभावेन साधुः इति। प्रकृष्टं साधनं तु नास्ति, परन्तु तत्र तृतीया दृश्यते लोके। तस्मात् तादृशप्रयोगाणां साधुत्वकल्पनार्थं वार्तिकम् अवतरति प्रकृत्यादिभ्यः उपसंख्यानम् इति। प्रकृत्यादिभ्यः अपि तृतीया भवति इति। तेन प्रकृत्या सुन्दरः, प्रकृत्या साधुः, प्रायेण याज्ञिकः, गोत्रेण गार्ग्यः इत्यादि विषमेन गच्छति, समेन गच्छति, द्विद्रोणेन धान्यं क्रीणाति, सुखेन याति, दुःखेन याति इत्यादीनि लौकिक उदाहरणानि। नाम एते लौकिकप्रयोगाः अनेन वार्तिकेन सिद्धाः। एवञ्च क्वचित् करणसंज्ञायां सत्यां तृतीयापि दृश्यते, तस्मिन्नेव स्थाने द्वितीयापि दृश्यते। तदर्थं यथा दिवधातोः विषये अक्षैः दीव्यति, द्यूतक्रीडां करोति इति। अक्षैः दीव्यति, लोके अक्षान् दीव्यति इत्यपि प्रयोगः। तस्मात् सूत्रं दिवः कर्म च। दिवधातोः योगे साधकतमं कारकं कर्मसंज्ञमपि स्यात्। अर्थात् द्यूतक्रीडायां साधकतमं साधनं वर्तते अक्षाः। इदानीम् अक्षैः दीव्यति इत्येव खलु स्यात्। दिवः कर्म च इत्यनेन दिवः कर्मसंज्ञायां सत्याम् अक्षान् दीव्यति इति द्वितीया विभक्तिरपि भवति। एवञ्च अपवर्गे तृतीया इति। अपवर्गे तृतीया इति सूत्रस्य एषः अर्थः भवति। अपवर्गः नाम फलप्राप्तिः। कौमुद्याम् उक्तमेव अस्ति, स्पष्टम्। अपवर्गः फलप्राप्तिः इति। तस्यां द्योद्यायां कालाध्वनोरत्यन्तसंयोगे तृतीया स्यात् इति। नाम फलप्राप्तिः यदि द्योद्यते तदानीं काले अध्वसंयोगे च तृतीया स्यात्। किम् उदाहरणम्? अन्ना क्रोशेन वा अनुवाकः अधीतः इति। अन्ना क्रोशेन वा अनुवाकः अधीतः। अत्र अनुवाकस्य अध्ययनम् एव फलप्राप्तिः। अनुवाकः अधीतः तु नाम फलप्राप्तिः द्योद्यते। केन? अन्ना। तर्हि फलप्राप्तौ द्योद्यायाम् अन्ना इति अत्यन्तसंयोगे नाम सम्पूर्णं दिनं यदि पठति तर्हि आदिनं यदि पठति तर्हि अधीते तर्हि अन्ना इति तृतीयापि भवितुम् अर्हति कालविषये। क्रोशेन अनुवाकः अधीतः। क्वचित् गच्छन् अध्ययनं करोति,
एकक्रोशदूरं गच्छन् अविच्छिन्नरूपेण अध्ययनमपि करोति, अनुवाकस्य अध्ययनमपि करोति, तर्हि क्रोशेन, यतः फलप्राप्तिः द्योत्यते, क्रोशेन सूत्रम् अधीतं, क्रोशेन एकः अनुवाकः अधीतः, क्रोशेन एकः पादः अधीतः अष्टाध्याय्याः, एकक्रोशदूरं गच्छति, तस्मिन् समये एषः अध्वनि अध्ययनं करोति अविच्छिन्नरूपेण। तदानीं कियद्दूरम् अधीतं? क्रोशेन अनुवाकः अधीतः इति अपवर्गे द्योद्ये कालाद्वनोः अत्यन्तसंयोगे तृतीया विभक्तिः भवति इति। एवञ्च सहयुक्ते प्रधाने इति सहयुक्ते अप्रधाने, सह इति शब्देन वा तदर्थेन वा युक्ते अप्रधाने विषये तृतीया विभक्तिः स्यात्। उदाहरणं पुत्रेण सह आगतः पिता, सह इति पदस्य प्रयोगः वर्तते, अप्रधानता अपि द्योत्यते, अप्रधानतायां द्योत्यायां सह इति पदस्य प्रयोगे अथवा तदर्थकपदप्रयोगे वा तृतीया विभक्तिः भवति। एवञ्च तत्र सहयुक्ते प्रधाने पुत्रेण सह आगतः पिता इत्यत्र तृतीया पुत्रेण इति। एवञ्च येनाङ्गविकारः, येन अंगेन विकृतेन अंगिनः विकारः लक्ष्यते ततः तृतीया विभक्तिः विधीयते अनेन सूत्रेण। येन अंगेन विकृतेन अंगिनः शरीरिणः विकारः लक्ष्यते ततः तृतीया भवति। उदाहरणं नेत्रेण काणः, नेत्रेण अंगेन विकारः लक्ष्यते, तर्हि काणत्वं केन? नेत्रेण, तस्मात् नेत्रेण काणः इति। काणत्वे तु अंगविकारः एव कारणं भवति, तस्मिन् अंगविकारे तृतीया विभक्तिः भवति, तेन अक्ष्णा नेत्रेण इति तृतीया, अक्ष्णा काणः नेत्रेण काणः इति। इदानीम् एवम् एतत् पादेन इत्यादि रूपेण उदाहरणानि अस्माभिः ऊह्यानि। इत्थम्भूतलक्षणे इति सूत्रेण अपि कंचित् प्रकारं प्राप्तस्य लक्षणे तृतीया विभक्तिः विधीयते अनेन सूत्रेण। उदाहरणार्थं जडाभिः तापसः, अर्थात् जडा ज्ञापयति तापसत्वम्। इत्थम्भूतलक्षणे एतादृशलक्षणविशिष्टः तापसी इति जडया तत् ज्ञायते, तेन जडाज्ञाप्य तापसत्वविशिष्टः इत्यर्थः अत्र। तर्हि जडाज्ञाप्य तापसत्वविशिष्टः इत्यस्मिन् अर्थे तु जडाभिः इति तृतीया विभक्तिः, जडाभिः तापसः, नाम इत्थम्भूतलक्षणे इति सूत्रेण जडाभिः इत्यत्र तादृशलक्षणे जडाभिः तापसत्वं ज्ञायते इति कारणतः जडाभिस्तापसः इति तृतीया विभक्तिः। एवं हेतौ अपि तृतीया विधीयते। द्रव्यादिसाधारणं निर्व्यापारसाधारणं च हेतुत्वम्। द्रव्यादिसाधारणं निर्व्यापारसाधारणं च हेतुत्वम्।
करणत्वन्तु क्रियामात्रविषयं व्यापारनियतञ्च। नाम हेतोः करणस्य च एषः भेदः। हेतुः नाम द्रव्यादिसाधारणं निर्व्यापारसाधारणं, करणत्वञ्च क्रियामात्रविषयं व्यापारनियतञ्च इति। इदानीं कुलालः दण्डेन घटं निर्माति। कुलालः दण्डेन घटं निर्माति। अत्र घटस्य हेतुः दण्डः, तस्मात् दण्डेन घटः इति तृतीया विभक्तिः। भगवद्दर्शनस्य हेतुः पुण्यं, तर्हि पुण्येन भगवान् दृष्टः, पुण्येन भगवान् दृष्टः इति। भगवद्दर्शनस्य हेतुः किमस्ति? अत्र पुण्यं वर्तते, तस्मात् पुण्येन भगवान् दृष्टः इति। अर्थात् भगवद्दर्शनं यद्यपि फलं, भगवद्दर्शनफलं तत्र पुण्यरूपेण एव तत्फलं प्राप्तं, तस्मात् फलमपि अत्र हेतुः उच्यते, तस्मात् पुण्येन दृष्टः भगवान् इति। एवञ्च हेतौ अपि तृतीया विभक्तिः भवति। एवं हेतौ तृतीया यदि भवति तत्र अवश्यमेव करणसंज्ञा तृतीया विभक्तिश्च इति सिद्धं। तदेव भर्तृहरिणा संगृहीतं क्रियायाः परिनिष्पत्तिः यद्व्यापारादनन्तरं विवक्ष्यते यदा तत्र करणं तत् तदा स्मृतम् इति। करणम् इति तत् स्मृतं, तस्मिन् करणे तृतीया विभक्तिः विधीयते, कर्तृकरणयोः तृतीया इति। तेन अत्र तृतीया सिद्धा इति। एतावत् पर्यन्तं कर्ता कर्म करणम् इति त्रितयम् अस्माभिः विचारितं। स्वतन्त्रः कर्ता इति कर्तृसंज्ञा, ईप्सिततमं कर्म इति कर्मसंज्ञा, कर्तुः ईप्सिततमं कर्म इति कर्मसंज्ञा, साधकतमं करणम् इति करणसंज्ञा च। एवं स्वातन्त्र्येण अभिहिते कर्तरि क्रियया प्रथमा विभक्तिः, कर्तुः ईप्सिततमं कर्म इति कर्म संज्ञायां सत्यां द्वितीया विभक्तिः, कर्मणि द्वितीया इति। साधकतमं करणम् इत्यनेन यत्र करणकारकं तत्र कर्तृकरणयोस्तृतीया इति तृतीया विभक्तिः इति। कर्ता कर्म च करणम् इति त्रितयम् अस्माभिः विचारितं। सम्प्रति सम्प्रदानं विचारयिष्यते। किं नाम सम्प्रदानं? सम्प्रदाने च चतुर्थी भवति इति तु स्पष्टं। सम्प्रदानं नाम किं? कर्मणा यम अभिप्रैति ससम्प्रदानम् इति सूत्रं। कर्मणा यम अभिप्रैति ससम्प्रदानम्। कर्मणा इत्युक्ते दानस्य कर्मणा यम अभिप्रैति सः सम्प्रदानसंज्ञकः स्यात् इति सूत्रार्थः। कर्मणा नाम दानकर्मणा, दानकर्मणा यम अभिप्रैति सः सम्प्रदानसंज्ञकः स्यात् इति सूत्रार्थः। सम्प्रदाने सति चतुर्थी विभक्तिः भवति, चतुर्थी सम्प्रदाने इति। उदाहरणं विप्राय गां ददाति इति।
अत्र ददाति कर्मणा यः अभिप्रेतः भवति विप्रः सः संप्रदानसंज्ञकः भवति। तर्हि विप्रे संप्रदानसंज्ञा सिद्धा, तस्मात् चतुर्थी संप्रदाने इति विप्रशब्दात् चतुर्थी विभक्तिः, तेन विप्राय इति। गां ददाति, किं ददाति इति पृष्टे गाम् इति अर्थः आगच्छति, तस्मात् गाम् इति द्वितीया ईप्सिततमं तत् द्वितीया विभक्तिः। तदेव भर्तृहरिणा उक्तम् अनिराकरणात् कर्तुः त्यागाङ्कं कर्मणेप्सितं प्रेरणानुमितिभ्यां वा लभते संप्रदानताम् इति। अर्थात अनिराकरणात् कर्तुः त्यागाङ्कं कर्मणा ईप्सितम्। कर्तुः अनिराकरणात् त्यागस्य यदङ्गं तत् कर्मणा ददाति कर्मणा ईप्सितं भवति। प्रेरणानुमतिभ्यां वा लभते संप्रदानताम्। प्रेरणया अनुमत्या वा संप्रदानता इति लभ्यते। संप्रदानसंज्ञायां सत्यां चतुर्थी विभक्तिः विप्राय गां ददाति इति। अत्रापि अनभिहिते इत्येव। यतः यदि क्रियया साक्षात् अभिहितः भवति तर्हि प्रथमा एव भवति। यथा दानीयो विप्रः इति अभिधानं तावत् तिङ् कृत् समासैः। अत्र कृदन्तेन दानीय शब्देन साक्षात् अभिधीयते विप्रः, दानीयः विप्रः इति। अभिहिते तु कर्तरि प्रथमा एव विप्रः इति। क्रियया साक्षात् अनभिहिते एव तत्र चतुर्थी भवति, विप्राय गां ददाति। यदि साक्षात् क्रियया अभिधीयेत कृदन्तेन वा तिङन्तेन वा तर्हि तु प्रथमा एव भवति दानीयः विप्रः इति। अत्र कर्मणायमभिप्रैति ससंप्रदानम् इति क्रिययायमभिप्रैति सोऽपि संप्रदानम् इति वार्तिककारः अवदत्। सूत्रकारेण उक्तं कर्मणायमभिप्रैति ससंप्रदानमिति। वार्तिकम् अवतरति क्रियया यम् अभिप्रैति सोऽपि संप्रदानम् इति। क्रियया कथम् अभिप्रैति इत्युक्ते पत्ये शेते इति। इदानीं शयनक्रिया तावत् पत्ये एव भवति। तस्मात् क्रिययापि यदि अभिप्रैति सोऽपि संप्रदानत्वं भजते। तस्मात् पत्ये शेते इति चतुर्थी। एवञ्च कर्मणा यमभिप्रैति ससंप्रदानम् इति सूत्रेण संप्रदानसंज्ञा चतुर्थी संप्रदाने इति सूत्रेण संप्रदाने सति चतुर्थी विभक्तिः इति च सिद्धम्। इदानीम् अत्र पशुना रुद्रं यजते पशुं रुद्राय ददाति इत्यर्थके वाक्ये कथं तत्र रुद्राय ददाति इति खलु अर्थः तत्र। तर्हि पशुना इति कथं तृतीया? पशुं रुद्राय ददाति इत्यर्थके पशुना रुद्रं यजते इत्यत्र कथं रुद्रम् इति। यजेः कर्मणः करणसंज्ञा संप्रदानस्य च कर्मसंज्ञा इति वार्तिकेन इदं सिद्धम्। यजधातोः योगे कर्मणः करणसंज्ञा भवति। कर्मणः करणसंज्ञा भवति, संप्रदानस्य च कर्मसंज्ञा भवति।
वस्तुतः पशुं रुद्राय ददाति इति वाक्यं। पशुम् इति कर्म, तस्मिन् कर्मणि करणसंज्ञा विधीयते वार्तिकेन, तेन पशुना इति सिद्धम्। रुद्रम् इति यद्वर्तते वस्तुतः रुद्राय इति, संप्रदानस्य रुद्राय ददाति इत्यर्थः। तर्हि संप्रदानस्य च कर्मसंज्ञा इति वार्तिककारैः उक्तं। तस्मात् रुद्राय इति स्थाने, संप्रदानस्य स्थाने कर्म विहितं, तेन कर्मणि द्वितीया इति द्वितीया विभक्तिः पशुना रुद्रं यजते इति। वस्तुतः पशुं रुद्राय ददाति इत्येव तात्पर्यं। पशुं रुद्राय ददाति इत्येव तात्पर्यं। तस्मिन् तात्पर्यके अस्मिन् वाक्ये पशुना रुद्रं यजते इत्यस्मिन् वाक्ये कथं पशुना इति कर्मणः करणसंज्ञा, रुद्राय इति संप्रदानस्य च कर्मसंज्ञा रुद्रमिति पृष्टे तत्र वार्तिकं समाधानम् उपस्थापयति। यजेः कर्मणः करणसंज्ञा संप्रदानस्य च कर्मसंज्ञा इति वार्तिकेन एतस्य वाक्यस्य साधुत्वं वक्तव्यं भवति। एवञ्च केषाञ्चित् धातूनां योगे, शब्दानां योगेपि संप्रदानसंज्ञा भवति। उदाहरणार्थं रुच्यर्थानां प्रीयमाणः इति। रुच्यर्थानां प्रीयमाणः इति द्विपदं सूत्रम्। रुच्यर्थानाम् इति धातुः निर्दिश्यते। रुच्यर्थानां धातूनां योगे प्रीयमाणः यः अर्थः सः संप्रदानं स्यात् इति सूत्रार्थः। रुच्यर्थानां धातूनां योगे प्रीयमाणः अर्थः संप्रदानसंज्ञकः स्यात् इति। उदाहरणं हरये भक्तिः रोचते इति। रुचु धातुः अत्र अस्ति। कस्मै रोचते? प्रीयमाणः अर्थः हरये भक्तिः रोचते इति। अन्यकर्तृकः अभिलाषः रुचिः। रुचिः नाम अन्यकर्तृकः अभिलाषः। अभिलाषः इति पुंसि प्रयोगः, अभिलाषा इति असाधुः। अभिलाषः, अभिलाषः अन्यकर्तृकः भवति चेत् तस्य एव रुचिः इति नाम। तर्हि हरये भक्तिः रोचते इति। हरिनिष्ठप्रतीतेः भक्तिः कर्त्री। हरिनिष्ठप्रतीतेः कर्त्री का भक्तिः। भक्तिः रोचते। प्रीयमाणः अर्थः कः? हरिः। प्रीयमाणः अर्थः कः? हरिः। तस्मिन् अर्थे संप्रदानसंज्ञा भवति। तस्मात् हरये इति। मह्यम् आम्रफलं रोचते। आम्रफलं रोचते। आम्रफलं रोचते इति प्रतीति विषयः आम्रफलं कर्त्री। कस्मै रोचते? प्रीयमाणः अर्थः कः? अस्मत्शब्दवाच्यः मह्यम् इति। तस्मात् मह्यम् आम्रफलं रोचते। रमेशाय तक्रं रोचते इति। तक्रं तु कर्तृ। तस्य प्रीयमाणः अर्थः रमेशः। तस्मात् रमेशे संप्रदानता भवति। तेन रमेशाय तक्रं रोचते इति प्रीयमाणे अर्थे संप्रदानसंज्ञायां सत्यां चतुर्थी विभक्तिः रमेशाय इति। इदानीं प्रीयमाणः इत्येव
न तु अन्यत्र। यदि प्रीयमाणः अर्थः चेतेव तस्मिन् प्रीयमाणे अर्थे सम्प्रदानसंज्ञा भवति हरये, मह्यं, शिवाय, रमेशाय इति। एवञ्च श्लाघ ह्नुङ् स्थाशपां ङीप्स्यमाणः इति सूत्रम्। एतेषां प्रयोगेपि बोधयितुम् इष्टः यः अर्थः सः सम्प्रदानं स्यात्। गोपी स्मरात् कृष्णाय श्लाघते हनुते तिष्ठते शपते वा। इदानीं कृष्णाय श्लाघते गोपी, नुते गोपी, तिष्ठते गोपी, शपते गोपी कृष्णाय इति। ङीप्स्यमाणः यः अर्थः कृष्णः तस्मिन् अर्थे सम्प्रदानसंज्ञा भवति। तेन ङीप्स्यमाणः